अथ श्री महागौरी स्तोत्रम्। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरीं शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः, ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ, कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरीं शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः, ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ, कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरीं शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पटाम्बरपरिधानां मृदुहास्यां। नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः, ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ, कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरीं शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थितां अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः, ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ, कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरीं शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थितां अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः, ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ, कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरीं शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः, ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ, कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरीं शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः, ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ, कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरीं शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः, ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ, कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरीं शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः, ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ, कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरीं शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः, ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ, कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरीं शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः, ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ, कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरीं शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं। वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः, ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ, कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरीं शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः, ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ, कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरीं शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः, ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ, कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरीं शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः, ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ, कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरीं शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः, ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ, कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरीं शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं। कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां। सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः, ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ, कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरीं शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं। पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां। सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः, ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ, कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरीं शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं। पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां। सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः। ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ। कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरीं शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः। ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ। कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरीं शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः। ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ। कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ।